श्रीगुरुभ्यो नमः हरि ओ सहस्रशीर्षम् देवौ विश्वाक्षौ विश्वशम्भुवम् विश्वन्नारायणम् देवमक्षरं परमं पदम् विश्वतः परमा नित्यम् विश्वन्नारायणगं हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगृम् शाश्वतगं शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायण परो ज्योतिरात्मा नारायणः परः नारायण परम् ब्रह्म तत्त्वम् नारायणः परः नारायणपरो ध्याताध्यानम् नारायणः परः यच्च किञ्चित् जगत् सर्वम् दृश्यते ए अन्तर वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगम् समुद्रेन्तम् विश्वशम्भुवम् पद्मकोश प्रतीकाशरम् हतयम् चाप्यधो मुखम् अधो निष्ठ्याभितस्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततगम् शिलाभिस्तुलम् कोशसन्निभम् तस्यान्ते सुषिरगम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महान् अग्निर्विश्वार्चिर्विश्वतोमुकः सोऽग्रभुग्विभजन्तिष्टन्नाहारमजरः कविः रश्मयस्तस्य सन्तता सन्तापयति स्म तस्य मध्ये वह्नि शिखा अणीयो ओर्ध्वा व्यवस्थितः नीलतो यद मध्यस्ताद्विद्युल्लेखे बभास्पर नीवारशोकवत्तन्वीपीताभा आस्पत्यणुपमा तस्या आ मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म सशिभः स हरिः सेन्द्रः सोऽक्षरः परम स्वराट् हृदगम् सत्यम् परम् ब्रह्म पुरुषम् कृष्ण पिङ्गलम् विरूपाक्षौ विश्वरूपाय वै नमो नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओ शान्ति शान्ति शान्तिः हरिः ओम् तत्सर्वं श्रीकृष्णार्पणमस्तु